ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదః న శృణ్వన్నోతిభిశ్చేదసాదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతి ధీనామభిత్రయవతు. గణేశాయ నమః. సరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. భద్రం కర్ణేభిః శృణుయామ దేవాః భద్రం పశ్యేమాక్షభిర్యజత్రాః స్థిరైరంగైః స్తుష్టువాగుంసస్తనూభిः వ్యశేమ దేవహితం యదాయుః. స్వస్తి న ఇంద్రో వృద్ధశ్రవాः స్వస్తి నః పూషా విశ్వవేదాः స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిః స్వస్తి నో బృహస్పతిర్దదాతు. ఓం శాంతి శాంతి శాంతి. నమస్తే గణపతయే త్వమేవ ప్రత్యక్షం తత్వమసి త్వమేవ కేవలం కర్తాసి త్వమేవ కేవలం ధర్తాసి త్వమేవ కేవలం హర్తాసి త్వమేవ సర్వం కల్విదం బ్రహ్మాసి త్వం సాక్షాదాత్మాసి నిత్యం. ఘృతం వచ్మి సత్యం వచ్మి అవత్వం మాం అవవక్తారం అవశ్రోతారం అవదాతారం అవధాతారం అవానోచానమవశిష్యం అవపశ్చాతాత్ అవపురస్తాత్ అవోత్తరాతాత్ అవదక్షిణాతాత్ అవచోర్ధ్వతాత్ అవాధరాతాత్. సర్వతో మాం పాహి పాహి సమంతాత్. త్వం వాङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयोऽभिज्ञानमयोऽसि. सर्वं जगदिदं त्वत्तो ध्यायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयिलयमेष्यति सर्वं जगदिदं त्वयि प्रतीयति. त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा आक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्तु वरुणं. गणादीं पूर्वमुच्चार्य वर्णादीं सदनन्तरम् अनुस्वारः परधरः अर्धेन्दुलसितं तारेण दग्धं एतत्तमनुस्वरूपं. गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च आन्त्यरूपं बिन्दुरुत्तररूपं. नाथः सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृद्गायत्रीछन्दः गणपतिर्देवता. ओं गं गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशं वन्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्. आविर्भूतं सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो राधपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय वरदनोत्तये नमः. ॐ निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः स्वर्णाय नमः स्वर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः जलाय नमः
जललिंगाय नमः आत्माय नमः आत्मलिंगाय नमः परमाय नमः परमलिंगाय नमः एतत् सोमस्य सूर्यस्य सर्वलिंगस्थापयति पाणिमन्त्रं पवित्रम् सद्यो जातं प्रबध्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरथरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्र प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्न षण्मुख प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णवक्षाय धीमहि तन्नो गरुड प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंह प्रचोदयात् भास्कराय विद्महे वरदुर्धराय धीमहि तन्नो आदित्य प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्नि प्रचोदयात् महादेवी च विद्महे विष्णुपत्नेश्च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् साई रामाय विद्महे आत्मारामाय धीमहि तन्नो बाबा प्रचोदयात् आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषस्तद्विश्वपदीपदी पदिं विश्वस्यात्मेश्वरगं शाश्वतगं जपमच्युतं नारायणं महात्मेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्यानं नारायणः परः यस्य किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिस्ततत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविनं समुद्रयन्तं विश्वशम्भुवं पद्मघोषप्रदेशाशकं हृदयं चाप्यतोमुखम् अधो निष्ठाविदस्यान्तेनाभ्यामुपरितिष्ठते ज्ञानमालाकुलं भाति विश्वस्यायतनं महत् सन्ततं शिलाभिस्वलं भक्त्या घोषसन्निभम् तस्यान्ते सुदृढं दोष्णं तस्मिन् धर्मं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभुग्रवजं दक्षिणाहारमजरकविः तर्यगूर्धमदस्यायीरक्तयस्य सुसन्तता सन्धामयदश्वं देहमापादतलमस्तकः तस्य मध्ये मन्यशिलायोर्ध्वाग्रस्थितः नीलतोयनमध्यस्था विद्युल्लेखे भास्वरः नैवार्भिमुखमध्यन्ये वेदावास्वत्यमोपमा तस्य आशिकाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र परमेश्वराय सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम्
ऊर्ध्वरेदम्बरोपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वेदसे सुनभाम सोमभराति हतोनितः अधिवेदः तदपरिषदु दुर्गानि विश्वानामेव सिन्धुं दलिताध्यग्ने तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु शुष्काम् दुर्गां देवीं शरणमहं प्रपद्ये सुदर्शने नमः अग्ने त्वं वारयानभ्यो अस्मान् स्वस्ति दुर्गानि विश्वा ऊष्णपृथ्वी बहुरामपृथ्वी भवादोगायतनयाययोः विश्वाणिनो दुर्गः जातवेदस्सिन्धुन्नहापादृशादिवर्षी अग्ने अद्रमन्मनसा गणानो अस्माकं भोग्यवदासमाम् रतनाजगं सहमानमुग्रमग्निकं हुदवर्मात्तदस्ताद सरपरिषदुर्गानि विश्वाक्षामध्येवो दुरिताध्यग्ने रत्नाशुमीभ्योत्वयसनातहो दानभ्यस्तदस्ति वाञ्छाग्नेर्धनमं विप्रयस्वास्मभ्यं ततो भगवाय तस्म ओभिर्दुष्टमहिषोर्षक्तं तमेहेन्द्रविष्णोर्सुन्दरेव आगस्य विष्णुमपि सम्पदानो वैष्णवें लोकयमादयन्ताम् आद्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् यथा देवी दुषमाणा न आघात् विश्वासी भद्रा सुमनस्यमाना त्वया दुष्टा ऋतमाना दुरुक्तान् बृहत्पदेव विदते सुवीराः त्वया दुष्टऋषद्भवति देभित्वया ब्रह्मा गतश्रयरुदत्वया त्वया दुष्टस्तित्रं विन्दते वसुदानो जुषत्वद्रविणो न मेदे मेधां महीन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना उमावादत्तां पुष्करप्रजा अप्सरासु जया मेधा गन्धर्वेषु जन्मनः दैवीं मेधा सरस्वती सामां मेधा सुरभिर्जुषतागुस्वाहा आमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगम्याम् ऊर्जस्वती पयसा बिन्वमाना सामां मेधा सुप्रतीकासु सन्ताम् मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयीन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो ददातु हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् कर्मणा न प्रजया धनेन त्यागेनैके मृधत्वमानुः परेण नागं नीतं गुहायां प्रागदेतद्यो विशन्ति वेदान्तविज्ञाननित्यधार्ता संन्यासयोगाध्यतय शुद्धसत्त्वाः हे ब्रह्मलोके सुपरान्तकाले परामृतात्मनिमुच्यन्ति सर्वे अग्रं विभावं परमेश्वबोधं यत्पुण्डरीकं पुरमध्यसग्रस्तम् तत्राविदघ्रं गगनं विशोघस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरस्य यः परः स महेश्वरः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्दिमोदो दैषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यादृशः शिवतमा शिवं बभूवधे धनुः विभाजनव्यायातपदयानो रुद्रमृडये याते रुद्रशिवा धनुरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिजागशीः यां शृङ्गिरिशन्तः विभर्षत्तव शिवां गिरिधृतामिरमाहिगुंसे पुरुषं जगत् शिवेन वचसाद्भागिरिशाच्छापदामसि यदा सर्वमिज्जगत् यक्ष्मकं सुमनासत् अद्य वोचदति भक्ता प्रथमो देव्योऽभिषगे अयीगुत्र सर्वाण्यम्बगन्धर्वाच्चयादुधान्या अदौ व्यस्ताम्रो अरुणोदमभृत्सु मङ्गलः ये क्षेमागं रुद्राभितो दिक्षु शतासहस्रतो वैशाखं वेणयीमहे वदर्पतिलीलग्रीवो विलोहितः उदयनं गोपादृशन्नदृशन्नदहार्यः उदयनं विश्वाभूतानि स दृष्टो मृडयादिनः नमोऽस्मलीलग्रीवाय सहस्राचार्य मीडुषे अधो ये अस्य रत्वानोऽहं देभ्यो गण्यमः
ब्रह्मणोराग्नियोर्जाम् यास्तदेस्तैकमपराधामगमोमप अमदत्तधनुस्तगुं सहस्राचरदशुदे विशीर्षल्याढामुकाशिमोरसुमनाभव विद्युन्दनुर्गमद्दिनो विशल्यो बाणभागमुद अनेशन्दशेषु महापुरश्शनिशङ्गतिः याते हेदर्मी दुष्टमहस्ते बभूवधेदनुः यास्मान् विश्वदष्टमयज्ञया परिभुजा नमस्ते अस्मायुधायाय तदाय दुष्टमे उपाभ्यामुदधे नमो बाहुभ्यां तव धन्वने परिदेशो हेतिरस्मान् नक्तु विश्वतः अधो यस्तवारे अस्मन्निदेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिवाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ हर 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 नमः सोमाय रुद्राय नमः ताम्राय दारुणाय नमः शृंगाय पशुपतये नमः उग्राय भीमाय नमो अग्रे भदाय दूरे भदाय नमो हन्त्रधनीय नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे समयो भवे नमः शङ्कराय यस्कराय नमः शिवाय नमस्तीर्थ्याय गोल्याय नमः पार्याय भार्याय नमः प्रतरणाय चोत्तरणाय नमः आधार्याय दानाभ्याय नमः स्तुत्याय दमेभ्याय नमः श्रीखत्याय प्रभाक्षाय ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् सन्नच मे मयश्च मे भयञ्च मे रुगामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे मे धत्ताच मे श्रेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविश्च मे ज्ञात्रञ्च मे दूश्च मे मृदूश्च मे धैर्यञ्च मे लयश्च मरुदञ्च मे अमृतञ्च मे लक्ष्मञ्च मे रामयश्च मे जीवानुश्च मे दीर्घायुध्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सुषाच मे सुदिनञ्च मे सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् तमोऽहं विश्वतो भृत्वा अत्यतिष्ठदशाङ्गुलम् पुरुषये वेदगुं सर्वम् यद्भूतं यत्तपभ्युम् कुलामृतत्वस्येषाणः जगन्नेनाधिरोहति एतावाणस्य महिमा अदोऽध्यायागच्छमोरुषः आदोऽस्य विश्वाभूतानि कृपादस्यामृतं दिवे कृपाधूर्तौ दहेत्पुरुषः आदोऽस्य हेहाद्भवात्मनः ततो विष्णुं विक्रामद साधनारजने अभि तस्मात् विराडजायत विराजोऽधिपूरुषः तदाधोऽत्यरिच्छत पश्चाद्भो विमदो पुरः यत्पुरुषेण अभिषा एवायुज्यमदन्वतः वसन्तोऽस्याधीराज्यम् ग्रीष्मयुग्मः शरद्धविः हप्ताशासन्मरिदयः त्रिसप्तसमिदकृताः एवायुक्तज्ञम् तन्वानाः अबद्धम् पुरुषम् पशुम् अलं यज्ञम् वरेदे प्रोक्षन् पुरुषम् ध्यानमकृतः देवाविसन्त आध्यानिदेष्टय समाहादिज्ञाः सर्वभूतः अमृतम् प्रसदाध्यम् आरण्यान् ग्राम्यांश्च ये अस्माहादिज्ञाः सर्वभूतः सामान्यजग्रे छन्दागुं सुजग्रे तस्मात् तस्मादजायत तस्मादस्वागायन्त एकशोभयाततः तावोहदिग्रे तस्मात् तस्माज्जातायावयः यत्पुरुषं यततुः हरिताब्लिकल्पयन् मुरञ्जिमद्दिगो बाहो आहूरुपादा उच्छेद ब्राह्मणोः समुखमासीत् आहुराजन्यकृतः बहुरोदस्य वैश्यः अपदागुं शूद्रो जायत चन्द्रमामरसो जातः दिक्षो सूर्यो
जायत कालीन्द्रस्याग्निश्च प्राणात् वायुर्जायत आभ्यामासिदन्तरिक्षम् शेषोऽभ्यो समवर्तत अभ्याम् भोगजस्तोत्राहात् तथा लोकागमकल्पयन् एताहमेदम् पुरुषम् आदित्यवर्णम् तमसस्तुमारे सर्वाणि रूपाणि विचित्यवीरः आवाणि कृत्वा भवतयदास्ते पुरस्ताद्मुदाधार तत्कर्मविद्वान् प्रतिशतसदा तमेवं विद्वान् हृदयभवति पन्थायनाय विद्यते यज्ञेन यज्ञमैदन्तदेवाः तानि कर्माणि प्रथमान्यासन् देहान् महिमानि सुसन्ते यत्र पूर्वे साध्या सन्ति देवाः ॐ नमो नारायणाय ॐ अभ्यसम्बोधप्रदं वेदाश्च विश्वकर्मणः समर्थदादि तस्य द्रष्टा विदधद्रूपवेदे तत्पुरुषस्य विश्ववाजानमग्रे वेदाः वेदं पुरुषं वेदम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान् अमृतय भवति आन्यपन्था विद्यतेनाय प्रजापतिश्चर्यन्तः अजायमानो बहुधा विजायते तस्य देहामविजानन्ति योनिम् हरेर्जयनां पदमिच्छन्ति वेदसा ओ देवेभ्यः नमति ओ देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुजाय ब्राह्मये ऋतुं ब्राह्मं जनयन्तः देवः अग्रे तद्ब्रुवन् यस्वैवं ब्राह्मणो विद्या तस्य देवा असन्मते हरिस्तते लक्ष्मीष्टमध्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याघ्रम् इष्टं मनिषाणाम् अमं मनिषाणाम् सर्वं मनिषाणाम् तद्धियो रामजीवहे साधुं यज्ञाय साधुं यज्ञपदये भद्रत्वः तत्कर्मानुजेभ्यः ऊर्ध्वञ्जिगादुभेषुदम् कठिनोऽस्तु धिमदेः चतुष्पदे ॐ शान्तिः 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 गोपाम् पुष्पम् वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमावाम् पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति एवम् वेद योपामायतनम् वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योऽग्निरायतनम् वेद आयतनवान् भवति आपो वाग्निरायतनम् आयतनवान् भवति एवं वेद योपमायतनं वेद आयतनवान् भवति आयुर्वापामायतनम् आयतनवान् भवति योभायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपमायतनं वेद आयतनवान् भवति असो वै तपन्नवामायतनम् आयतनवान् भवति योमशतपदायतनं वेद आयतनवान् भवति आपो वामुशतपदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रभावापामायतनम् आयतनवान् भवति यच्चन्द्रपद आयतनं वेद आयतनवान् भवति आपो वै चन्द्रपद आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वामायतनम् आयतनवान् भवति नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्योपापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत् संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रदीयदाहिने नमो वयं वै श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यम्
कामेश्वरो वै श्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः यदक्षरपदभ्रष्टं मात्राहीनं दयद्भवेत् तत्सर्वं शून्यतां देवनारायणि नमोऽस्तुते जलकमिन्दुमात्राणि भगवादाक्षराणि च न्यूनानि चातिरिक्तानि समस्तदा ईश्वर अपराधसहस्राणि गृह्यन्ते हर्निशं मया दासोऽयमिति भावत्वा समस्तदा ईश्वर अन्यदाचरणं नास्ति त्वमेव चरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षदा ईश्वर हरि ओं दत्तत्रयिता ईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरि
साई गुरुवंदना सत्य साई जय जय देवी गिरिजा माता जय देवी गिरिजा माता जय देवी गिरिजा माता जय देवी गिरिजा माता जगदम्बे प्रणव स्वरूपिणे जगदम्बे प्रणव स्वरूपिणे जगदम्बे प्रणव स्वरूपिणे अष्टभुजान्विता अखिलाधारिणी अष्टभुजान्विता अखिलाधारिणी योगीश्वर हृदय निवासिनी योगीश्वर हृदय निवासिनी योगीश्वर हृदय निवासिनी योगीश्वर नमः पार्वती पतये हर हर नमः पार्वती पतये हर हर पार्वती पतये हर हर नमः पार्वती पतये हर हर शंकर महादेवा श्री राम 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 यदुनंदन हे घनश्याम श्री राम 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 यदुनंदन हे घनश्याम बोलो श्री राम जय राम जय राम श्री राम जय राम जय राम
बोलो राम सीताराम, बोलो श्याम राधे श्याम, बोलो राम सीताराम, बोलो श्याम राधे श्याम, बोलो राम सीताराम, बोलो श्याम राधे श्याम राधे श्याम। अयोध्यावासी राम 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 दशरथ नंदन राम। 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 सीता पावन जानकी जीवन सीता मोहन राम। सीता पावन जानकी जीवन सीता मोहन राम।
नंदन राम मुरली कृष्ण मुकुंद कृष्ण मोहन कृष्ण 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 मुरली कृष्ण मुकुंद कृष्ण मोहन कृष्ण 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 गोपी कृष्ण गोपाल कृष्ण गोवर्धन धर कृष्ण कृष्ण राधा कृष्ण बाल कृष्ण रास विलोला कृष्ण कृष्ण श्री कृष्ण भक्ति कृष्ण श्री सत्यसाई कृष्ण कृष्ण श्री कृष्ण भक्ति कृष्ण श्री सत्यसाई कृष्ण कृष्ण मुरली कृष्ण मुकुंद कृष्ण मोहन कृष्ण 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 गोपी कृष्ण गोपाल कृष्ण गोवर्धन धर कृष्ण कृष्ण राधा कृष्ण बाल कृष्ण रास विलोला कृष्ण कृष्ण श्री कृष्ण भक्ति कृष्ण श्री सत्यसाई कृष्ण कृष्ण श्री कृष्ण भक्ति कृष्ण श्री सत्यसाई कृष्ण कृष्ण मोहन कृष्ण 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 हे शेष शयन नारायण हे शेष शयन नारायण
నారాయణ వేదాభరణ నారాయణ శ్రీరామ శరణం శ్రీరామ శరణం శ్రీరామ శరణం భజే శ్రీరామ శరణం శ్రీరామ శరణం శ్రీరామ శరణం భజే శ్రీరామ శరణం శ్రీరామ శరణం శ్రీరామ శరణం శరణం భజే శ్రీరామ శరణం భజే శ్రీరామ శరణం భజే సదా సాయి రామ శరణం భజే సాయి రామ శరణం భజే సదా సాయి రామ శరణం భజే శ్రీరామ శరణం శ్రీరామ శరణం శ్రీరామ శరణం భజే से बोलो कुल बोलो सीताराम जय सीताराम प्रेम से बोलो सब मिल बोलो सीताराम जय सीताराम प्रेम से बोलो सब मिल बोलो सीताराम जय सीताराम प्रेम से बोलो सब मिल बोलो सीताराम जय सीताराम राधे श्याम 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 राधे श्याम
सीताराम जय सीताराम। वाहे गुरु जी बोलो। वाहे गुरु जी बोलो। वाहे गुरु जी बोलो। सतनाम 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 जी बोलो। नित्य जपिए तेरा नाम जी बोलो। नाम सतनाम सतनाम जी बोलो। राम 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 जी बोलो। राम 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 जी बोलो। नित्य जपिए राम नाम जी बोलो। कृष्ण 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 जी बोलो। कृष्ण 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 जी बोलो। नित्य जपिए कृष्ण नाम जी बोलो। जपिए कृष्ण नाम जी बोलो। नित्य जपिए कृष्ण नाम जी बोलो। गुरु वाहे गुरु जी बोलो। सतनाम सतनाम जी बोलो। राम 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 जी बोलो। कृष्ण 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 जी बोलो। नित्य जपिए कृष्ण नाम जी बोलो। गोविंद जय जय गोपाल जय जय। गोपाल जय जय। राधा रमण हरि गोविंद जय जय। गोविंद जय जय गोपाल जय जय। गोपाल जय जय। गोपाल जय जय। राधा रमण हरि गोविंद जय जय। राधा रमण हरि गोविंद जय जय। वाहे गुरु जी बोलो। गुरुवायूरपुर श्री हरि कृष्ण नारायण गोपाल। गुरुवायूरपुर श्री हरि कृष्ण नारायण गोपाल। गुरुवायूरपुर श्री हरि कृष्ण नारायण गोपाल। माधव मुरलीधारी नारायण गोपाल। नारायण गोपाल श्री हरि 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 नारायण गोपाल। गोवर्धन गिरधारी मुरारी नारायण गोपाल। कुंद माधव मुरलीधारी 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 नारायण गोपाल। गुरुवायूरपुर श्री हरि कृष्ण नारायण गोपाल। गुरुवायूरपुर श्री हरि कृष्ण नारायण गोपाल। कुंद माधव मुरलीधारी नारायण गोपाल। कुंद माधव मुरलीधारी नारायण गोपाल। नारायण गोपाल श्री हरि नारायण गोपाल। नारायण गोपाल श्री हरि नारायण गोपाल। नारायण गोपाल श्री हरि नारायण गोपाल। गोवर्धन गिरधारी मुरारी नारायण गोपाल। कुंद माधव मुरलीधारी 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 नारायण गोपाल। गुरुवायूरपुर श्री हरि कृष्ण नारायण गोपाल। आदि नारायण साई नारायण। हरि नारायण हरि नारायण। आदि नारायण साई नारायण। हरि नारायण हरि नारायण।
चित चोरा मुरली वाला, चित चोरा मुरली वाला, चोरा मुरली वाला, चित चोरा मुरली वाला, लाल नंद गोपाला, लाल नंद गोपाला, लाल नंद गोपाला, भजो भजो विठ्ठला पांडुरंग विठ्ठला, भजो भजो विठ्ठला पांडुरंग विठ्ठला, पंढरीनाथ पांडुरंग भज मन विठ्ठला, भजो भजो विठ्ठला पांडुरंग विठ्ठला, भजो विठ्ठला पांडुरंग विठ्ठला, विठ्ठला साईनाथ विठ्ठला, परमेश्वरा सत्यसाई विठ्ठला, अगुवाई विठ्ठला रंगसाई विठ्ठला, अगुवाई विठ्ठला रंगसाई विठ्ठला, विठ्ठला पांडुरंग विठ्ठला.
సమస్తలోకా సుఖినో భవంతు సమస్తలోకా సుఖినో భవంతు సమస్తలోకా సుఖినో భవంతు